प्रपन्नः त्वमिमन्यो विभूत्योऽयस्वयम्भूद्भावोऽभिमातिशाः विश्वदर्शनिस्सहरिस्सहावदानस्मत्वजप्रदनादिः भागस्मन्नवरेतोऽस्मिदभकृत्वादविशस्य प्रदेतः अयन्ते अस्युपमेख्यर्वान् प्रतीचेन सहुरे विश्वधायः मन्यो वज्रन्नभिमामाववृत्स्वहना वदस्योऽन्ददवोऽध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि जुहोमिते धरुणं मध्वो अग्रमुभावुपांशु प्रथमाभिभावा त्वया मन्यो सरधमारुजन्तो अर्षमाणा सदृशिता मरुत्वः तिग्मेशभायुधारं दिशानाभिप्रयो तुनरो अग्निरूपाः अग्निर्वमन्यात्विषितः सहस्वरेणानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभजस्व वेदो निमानो विमृधो नदस्व सहस्वमन्यो अभिमादिमस्मे रुजन् रुणन् प्रमुरणन् प्रेहिशत्रूनो उग्रन्थे पाजो नन्वारुरुध्रे वसीवसन्नयसजेकजत्वम् एको बहूनामसि मन्यवेलितो विषंयुतये संधिजादि अकृत्वरुक्त्वया ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवन् ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयं च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठपृतन्यतः अधरे सन्तु शत्रवः इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदे धरतु देवे जुषतां कांसोऽस्मितां हिरण्यप्राकारां ज्वलन्तीं धृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्तां त्वामिहोपक्वये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायात्तराजास्य वाक्या अलक्ष्मीः उपैतुमां देवसखकीर्तिश्च मणिनाथः प्रादर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहो अभूतिमसवृद्धिं च सर्वान् निर्नुदवे गृहात् गन्धद्वारान्दुरादर्शान् नित्यपुष्टाङ्गन्दमूरि तारक रामाराव ट्रस्ट भवन शंकुस्थापन महोत्सव शुभकर्मणि संभवत्यपि मंत्रलोपे तंत्रलोपे क्रियालोपे भक्तिलोपे शक्तिलोपे शतमानं भवति शताय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति श्रीकान्ताय कल्याणनिधनेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् शुभगं शुभम्